ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ एकोननवतितमोऽध्यायः। श्रीशुक उवाच सरस्वत्यास्तटे राजन् नृषयः सत्रमासत वितर्कसमभूतेषां त्रिष्वधीशेषु को महान् तस्य जिज्ञासया ते वै भृगुं ब्रह्मसुतं नृप तज्ञप्त्यै प्रेषयामासुः सोऽभ्यगाद्ब्रह्मणः सभां न तस्मै प्रह्वनं स्तोत्रं चक्रे सत्त्वपरीक्षया तस्मै चुक्रोध भगवान् प्रज्वलन् स्वेन तेजसा स आत्मन्युत्थितं मन्युम् आत्मजायात्मना प्रभुः अशीशमध्यता वह्निं स्वयोन्यावारिणात्मभूः ततः कैलासमगमत् स तं देवो महेश्वरः परिरब्धुं समारेभे उत्थाय भ्रातरं मुदा नैचत्वं स्युत्पदक इति देवश्चुकोपः शूलमुद्यम्य तं हन्तुम् आरेभे दिग्मलोचनः पतित्वा पादयोर्देवी सान्त्वयामास तं गिरा अतो जगाम वैकुण्ठं यत्र देवो जनार्दनः शयानं श्रिय उत्सङ्गे पदावक्षस्य ताडयत् तत उत्थाय भगवान् सह लक्ष्म्या सतां गतिः स्वतल्पादवरुह्यात ननाम शिरसा मुनिम् आहते स्वागतं ब्रह्मन् निषीदात्रासने क्षणम् अजानतामागतान् वः क्षन्तुमर्हत नः प्रभो अतीव कोमलौ तात चरणौ ते महामुने इत्युक्त्वा विप्रचरणौ मर्दयन् स्वेन पाणिना पुनीः सह लोकं मां लोकपालं शमद्गतान् पादोदकेन भवतः तीर्थानां तीर्थकारिणा अद्याहं भगवन् लक्ष्म्या आसमेकान्तभाजनं वत्स्यत्युरसि मे भूतिः भवत्पादहतां हसः। श्रीशुक उवाच एवं ब्रुवाणे वैकुण्ठे भृगुस्तन्मन्द्रया गिरा निर्वृतस्तर्पितस्तूष्णीं भक्त्युत्कण्ठोऽश्रुलोचनः पुनश्च सत्रमाव्रज्य मुनीनां ब्रह्मवादिनां स्वानुभूतमशेषेण राजन् भृगुरवर्णयत् तन्निशम्यातमुनयो विस्मिता मुक्तसंशयाः भूयां संश्रद्धदुर्विष्णुं यतः शान्तिर्यतो भयं धर्मः साक्षाद्यतो ज्ञानं वैराग्यं च तदन्वितम् ऐश्वर्यं चाष्टधा यस्माद् यशश्चात्ममलापहम् मुनीनां यस्तदण्डानां शान्तानां समचेतसाम् अकिञ्चनानां साधूनां यमाहुः परमां गतिं सत्वं यस्य प्रिया मूर्तिः ब्राह्मणास्त्विष्टदेवताः भजन्त्यनाशिषः शान्ता यं वा निपुणबुद्धयः त्रिविधा कृतयस्तस्य राक्षसा असुराः गुणिन्या मायया सृष्टाः सत्वं तत्तीर्थसाधनं। श्रीशुक उवाच एवं सारस्वता विप्रा नृणां संशयनुत्थये पुरुषस्य पदाम्बोज सेवया तद्गतिं गताः। सूत उवाच इत्येतन्मुनितनयास्य पद्मगन्धपीयूषं भवभयभिः पुंसः सुश्लोकं श्रवणपुटैर्पिबध्यभीक्ष्णं पान्तोद्वभ्रमणपरिश्रमं जगाति। श्रीशुक उवाच एकदा द्वारवत्यां तु विप्रपत्न्या कुमारकः जातमात्रो भुवं स्पृष्ट्वा ममार किल भारत विप्रो गृहीत्वा मृतकं राजद्वार्युपदाय सः इदं प्रोवाच विलपन् नातुरो दीनमानसः
ब्रह्मद्विषषटधियो लुब्धस्य विषयात्मनः क्षत्रबन्धोः कर्मदोषात् पञ्चत्वं मे गतोर्भगः हिंसाविहारं नृपतिं दुःशीलमजितेन्द्रियं प्रजा भजन्त्यः सीदन्ति दरिद्रा नित्यदुःखिताः एवं द्वितीयं विप्रर्षिः तृतीयं त्वेवमेव च विसृज्य स नृपद्वारी तां गाथां समगायत तामर्जुन उपश्रुत्य कर्हिचित् केशवान्तिके परे ते नवमे बाले ब्राह्मणं समभाषत किं स्विद्ब्रह्मन् स्वन्निवासे इह नास्ति धनुर्धरः राजन्यबन्धुरेते वै ब्राह्मणा सत्र आसते धनदारात्मजा पृक्ता यत्र शोचन्ति ब्राह्मणाः ते वै राजन्यवेषेण नटा जीवन्त्यसुम्भराः अहं प्रजावां भगवन् रक्षिष्ये दीनयोरिह अनिस्तीर्णप्रतिज्ञोऽग्निं प्रवेक्ष्ये हतकल्मषः ब्राह्मण उवाच सङ्कर्षणो वासुदेवः प्रद्युम्नो धन्विनाम्बरः अनिरुद्धो प्रतिरतो न त्रातुं शक्नुवन्ति यत् तत्कथं नु भवान् कर्म दुष्करं जगदीश्वरैः चिकीर्षसि त्वं बाले स्यात् तन्न श्रद्धत्महे वयम् अर्जुन उवाच नाहं सङ्कर्षणो ब्रह्मन् न कृष्णः कार्ष्णिरेव च अहं वार्जुनो नाम गाण्डीवं यस्य वै धनुः मावमंस्ता मम ब्रह्मन् वीर्यं त्र्यम्बकतोषणं मृत्युं विजित्य प्रधने आनेष्येते प्रजां प्रभो एवं विश्रम्भितो विप्रः पाल्गुनेन परन्तप जगाम स्वगृहं प्रीतः पार्थवीर्यं निशामयन् प्रसूतिकालासन्ने भार्याया द्विजसत्तमः पाहि पाहि प्रजां मृत्योः इत्याहार्जुनमातुरः स उपस्पृश्य शुच्यम्भो नमस्कृत्य महेश्वरं दिव्यान्यस्त्राणि संस्मृत्य सज्यं गाण्डीवमादधे न्यरुणत्सूतिकागारं शरैर्नानास्त्रयोजितैः तिर्यगूर्ध्वमधः पार्थः चकार शरपञ्जरं ततः कुमारसञ्जातो विप्रपत्न्या रुदन्मुहुः सद्यो दर्शनमापेदि सशरीरो विहाय सा तदाह विप्रो विजयं विनिन्दन् कृष्णसन्निधौ मौढ्यं पश्यत मे योऽहं श्रद्धदे क्लीबकर्तनं न प्रद्युम्नो नानिरुद्धो न रामो न च केशवः यस्य शेकुः परित्रातुं कोऽन्यस्तधावितेश्वरः दिगर्जुनं वृषावादं दिगात्मश्लाघिनो धनुः दैवोपसृष्टं यो मौढ्याद् आनिनीशति दुर्मतिः एवं शपति विप्रर्षो विद्यामास्ताय पाल्गुनः ययौ संयमनीमाशु यत्रास्ते भगवान् यमः विप्रापत्न्यमचक्षानः तत ऐन्द्रीमगात् पुरीम् आग्नेयीं नैऋतीं सौम्यां वायव्यां वारुणीमत रसातलं नाकपृष्ठं तिष्ण्यान्यन्यान्युदायुधः ततो लब्धद्विजसुतो यनिस्तीर्णप्रतिश्रुतः अग्निं विविक्षुः कृष्णेन प्रत्युक्तः प्रतिषेधता दर्शयेद्विजसूनोंस्ते मा वज्ञात्मानमात्मना ये ते नः कीर्तिं विमलां मनुष्यास्तापयिष्यन्ति इति सम्भाष्य भगवान् अर्जुनेन सहेश्वरः दिव्यं स्वरतमास्ताय प्रतीचिं दिशमाविशत्
सप्तद्वीपान् सप्तसिन्धून् सप्त सप्तगिरीनथ लोकालोकं तथातीत्य विवेश सुमहत्तमः तत्राश्वाशैब्यसुग्रीव मेघपुष्पबलाहकाः तमसि भ्रष्टगतयो बभूवुर्भरतर्षभ तान् दृष्ट्वा भगवान् कृष्णो महायोगेश्वरेश्वरः सहस्रादित्यसङ्काशं स्वचक्रं प्राहिनोत्पुरः तमसु घोरं गगनं कृतं महद् विदारयद्भूरितरेण रोचिषा मनोजवं निर्विविशे सुदर्शनं गुणच्युतो रामशरो यथा चमोः द्वारेण चक्रानुपतेन तत्तमः परं परं ज्योतिरनन्तपारं समश्नुवानं प्रसमीक्ष्य फाल्गुनः प्रताडिताक्षोभितदेक्षिणी उभे ततः प्रविष्टः सलिलं नभस्वता बलीयसैजद्बृहदोर्मिभूषणं तत्राद्भुतं वैभवनं द्युमत्तमं ब्राजन्मनिस्तम्भसहस्रशोभितं तस्मिन् महाभीममनन्तमद्भुतं सहस्रमूर्धन्यपनामनिद्युपिः विभ्राजमानं द्विगुणोल्बणेक्षणं सिताचलाभं शितिकण्ठजिह्वं ददर्श तद्भोगसुखासनं विभुं महानुभावं पुरुषोत्तमोत्तमं सान्द्राम्बुदाभं सुभिषङ्गवाससं प्रसन्नवक्त्रं रुचिरायतेक्षणं महामणिव्रातकिरीटकुण्डलप्रभापरिक्षिप्त सहस्रकुन्तलं प्रलम्बचार्वाष्टभुजं सकौस्तुभं श्रीवत्सलक्ष्मं वनमालयावृतं सुनन्दनन्दप्रमुखैः स्वपार्षदैः चक्रादिभिर्मूर्धितरैर्निजायुधैः पुष्या श्रिया कीर्त्य जया किलर्दिभिः निषेव्यमानं परमेष्टिनां पतिं ववन्द आत्मानमनन्तमच्युतो जिष्णुश्च तद्दर्शनजातसाध्वसः तावाह भूमा परमेष्टिनां प्रभुः बद्धाञ्जलिसस्मितं ऊर्जया गिरा द्विजात्मजा मे युवयोर्दिदृक्षुणा मयोपनीता भुवि धर्मगुप्तये कलावतीर्णाववनोर्भरासुरान् हत्वेगभूयस्त्वरयेतमन्तिमे पूर्णकामावपि युवां नरनारायणा वृषि धर्ममाचरतां स्थित्यै ऋषभौ लोकसङ्ग्रहम् इत्यादिष्टो भगवता तौ कृष्णौ परमेष्टिना ओमित्यानम्य भूमानम् आदाय द्विजधारकान् न्यवर्ततां स्वगं धाम सम्प्रहृष्टौ यथा गतं विप्राय ददतुः पुत्रान् यथा रूपं यथा वयः निशाम्य वैष्णवं धाम पार्थः परमविस्मितः यत्किञ्चित् पौरुषं पुंसां मेने कृष्णानुकम्पितम् इति दृशान्यनेकानि वीर्याणीह प्रदर्शयन् बुभुजे विषयान् ग्राम्यान् ईजे चात्यूर्जितैर्मकैः प्रववर्षाखिलान् कामान् प्रजासु ब्राह्मणादिषु यथा कालं यथैवेन्द्रो भगवान् श्रैष्ठ्यमास्थितः हत्वा नृपान् धर्मिष्ठान् घातयित्वार्जुनादिभिः अञ्जसा वर्तयामास धर्मं धर्मसुतादिभिः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे द्विजकुमारनयनं नाम 89तमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।
सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ 90तमोऽध्यायः। श्रीशुक उवाच सुखं स्वपुर्यां निवसन् द्वारकायां श्रियः पतिः सर्वसम्पत्समृद्धायां जुष्टायां वृष्णिपुङ्गवैः स्त्रीभिश्चोत्तमवेषाभिः नवयौवनकान्तिभिः कन्दुकादिभिर्हर्म्येषु क्रीडन्तीभिस्तडिद्युभिः नित्यं सङ्कुलमार्गायां मतच्युद्भिर्मतङ्गजैः स्वलङ्कृतैर्भटैरश्वैः रथैश्च कनकोज्ज्वलैः उद्यानोपवनाढ्यायां पुष्पितद्रुमराजिषु निर्विशद्भृङ्गविहगैः नाधितायां समन्ततः रेमे षोडशसाहस्र पत्नीनाम् एकवल्लभः तावद्विचित्ररूपोऽसौ तद्गृहेषु महर्दिषु प्रोत्पुल्लोत्पलकह्लार कुमुदाम्बोजरेणुभिः वासितामलतोयेषु कूजद्विजकुलेषु च विजहारविगाह्याम्भो हृदिनीषु महोदयः कुचकुङ्कुमलिप्ताङ्गः परिरब्धश्च योषिताम् उपगीयमानो गन्धर्वैः मृदङ्गपणवानकान् वादयद्भिर्मुदा वीणां सूतमागधवन्दिभिः सिच्यमानो अच्युतस्ताभिः हसन्तीभिः स्मरेचकैः प्रतिषिञ्चन् विचिक्रीडे यक्षीभिर्यक्षराडिव ताः क्लिन्नवस्त्रविवृतोर्कुचप्रदेशाः सिञ्चन्त्य उद्धृतबृहत्कभरप्रसूनाः कान्तं स्मरेचकजिगीरशयोपगुह्य जातस्मरोत्सवलसद्वदना विरेजुः कृष्णस्तु तत्स्तनविसज्जितकुङ्कुमस्रक् क्रीडाभिषङ्गधुतकुन्तलवृन्दबन्धः सिञ्चन्मुहुर्युवतिभिः प्रतिषिच्यमानो रेमे करेणुभिरिवेव पतिः परीतः नटानां नर्तकीनां च गीतवाद्योपजीविनां क्रीडालङ्कारवासांसि कृष्णोदात्तस्य च स्त्रियः कृष्णस्यैवं विहरतो गद्यालापेक्षितस्मितैः नर्मक्ष्मीलिपरिष्वङ्गैः स्त्रीणां किल हृदादियः ऊचोर्मुकुन्दै गदियो गिर उन्मत्तवज्जडं चिन्तयन्त्योऽरविन्दाक्षं तानि मे गदतः शृणु महिष्य ऊचुः कुमरि विलपसि त्वं वीतनिद्रानशेषे स्वपिति जगति रात्र्याम् ईश्वरो गुप्तबोधः वयमिव सखि कच्चिद् गाढनिर्भिन्नचेताः नलिननयनः सोदारलीलेक्षितेन नेत्रे निमीलयसि नक्तमदृष्टबन्धुः त्वं रोरवीषि करुणं भत चक्रवाकी दास्यं गता वयमिवाच्युतपादजुष्टां किं वा सृजं स्पृहयसे कबरेण वोढुं भो भो सदा निष्टनसे उदन्वत् अलब्धनिद्रोदिगतप्रजागरः किं वा मुकुन्दापहृतात्मलाञ्छनः प्राप्तां दशां त्वं च गतो दुरद्ययां त्वं यक्ष्मणा बलवतासि गृहीत इन्दो क्षीणस्तमो न निजदीदितिभीक्षिणोषि कच्चिन्मुकुन्दगतितानि यथा वयं त्वं स्मृत्य भोस्तगितगीरुपलक्ष्यसे नः किं त्वाचरितमस्माभिः मलयानिलते प्रियं गोविन्दापाङ्गनिर्भिन्ने हृदि रयसि न स्मरम् मेघश्रीमन् स्वमसि दयितो यादवेन्द्रस्य नूनं श्रीवत्साङ्कं वयमिव भवान् ध्यायति प्रेमबद्धः
अत्युत्कण्ठशबलहृदयोस्मद्विदो बाष्पधाराः स्मृत्वा स्मृत्वा विसृजसि मुहुः दुःखतस्तत्प्रसङ्गः प्रियरावपदानि भाषसे मृतसञ्जीविकया नया गिरा करवाणि किमध्यते प्रियं वद मे वल्गितकण्ठकोकिल न चलसि न वदस्युदारबुद्धि क्षितिधर चिन्तयसे महान्तमर्थम् अपि बत वसुदेवनन्दनाग्रिं वयम् इव कामयसे स्तनैर्विधर्तुं शुष्यद्रधाकर्षिता बत सिन्धुपत्न्यः सम्प्रत्यपास्तकमलश्रिय इष्टभर्तुः यद्वद्वयं मधुपतेः प्रणयावलोकम् अप्राप्य मुष्टहृदयाः पुरकर्षिता स्म हंसस्वागतमास्यतां पिब पयो ब्रूह्यङ्गशौरेः कथां दूतं त्वां नु विदाम कच्चिदजितः स्वस्यास्त उक्तं पुरा किं वा नश्चल सौहृदा स्मरति तं कस्माद् भजामो वयं शौद्रालापय कामदं श्रियमृते सैवैकनिष्ठा स्त्रियाम् इतीदृशेन भावेन कृष्णे योगेश्वरेश्वरे क्रियमाणेन माधव्यो लेभिरे परमां गतिं श्रुतमात्रोऽपि यस्त्रीणां प्रसह्याकर्षते मनः उर्गायोरुगीतो वा पश्यन्तीनां कुतः पुनः या सम्पर्यचरन् प्रेम्णा पादसंवागनादिभिः जगद्गुरुं भर्तृबुद्ध्या तासां किं वर्ण्यते तपः एवं वेदोदितं धर्मम् अनुतिष्ठन् सतां गतिः गृहं धर्मार्थकामानां मुहुश्चादर्शयत्पदम् आस्तितस्य परं धर्मं कृष्णस्य गृहमेदिनाम् आसन् 16,000 महिष्यश्च शताधिकम् तासां स्त्रीरत्नभूतानाम् 8 याः प्रागुदाहृताः रुक्मिणी प्रमुखा राजन् तत्पुत्राश्चानुपूर्वशः एकैकस्यां 10 कृष्णोज्जीजनदात्मजान् यावत्यात्मनो भार्याः अमोघगति ईश्वरः तेषामुद्नाम वीर्याणाम् 18 महारथाः आसन्नुदारयशसः तेषां नामानि मे शृणु प्रद्युम्नश्चानिरुद्धश्च दीप्तिमान् भानुर्येव च साम्बो मधुर्बृहद्भानुः चित्रभानुर्वृकोरुणः पुष्करो वेदबाहुश्च श्रुतदेवसुनन्दनः चित्रबाहुर्विरूपश्च कविर्न्यग्रोध एव च एतेषामपि राजेन्द्र तनुजानां मधुद्विषः प्रद्युम्नासीत् प्रथमः पितृवद्रुक्मिणीसुतः स रुक्मिणो दुहितरम् उपयेमे महारथः तस्मात् सुतो अनिरुद्धोऽभूत् नागायुतबलान्वितः स चापि रुक्मिणः पौत्रीं दौहित्रो जगृहे ततः वज्रस्तस्याभवत् यस्तु मौसलादवशेषितः प्रतिबाहुरभूत् तस्मात् सुबाहुस्तस्य चात्मजः सुबाहो शान्तसेनोऽभूत् शतसेनस्तु तत्सुतः न हि एतस्मिन् कुले जाता अधना बहुप्रजाः अल्पायुषोऽल्पवीर्याश्च अब्रह्मण्याश्च जज्ञिरे यदुवंशप्रसूतानां पुंसां विख्यातकर्मणां संख्या न शक्यते कर्तुम् अपि वर्षायुतैर्नृप 300,000,000 88 च आसन् यदुकुलाचार्याः कुमाराणाम् इति श्रुतं संख्यानं यादवानां कः
करिष्यति महात्मनां यत्रायुतानामयुत लक्षेणास्ते साहुकः देवासुराः वहता दैतेया ये सुतारुणाः ते चोत्पन्ना मनुष्येषु प्रजादृप्ता बबाधिरे तन्निग्रहाय हरिणा प्रोक्ता देवा यदोः कुले अवतीर्णा कुलशतं तेषां एकाधिकं नृप तेषां प्रमाणं भगवान् प्रबुद्वेनाभवद्हरिः ये चानुवर्तिनस्तस्य ववृदुः सर्वयादवाः शय्यासनाटनालाप क्रीडा स्नानादिकर्मसु न विदुः सत्तमात्मानं वृष्णयः कृष्णचेतसः तीर्थं चक्रे नृपोन्नं यदजनियदुषु स्वस्तरित्पादशौचं विद्विट्स्निग्धा स्वरूपं ययुरजितपरा श्रीर्यधर्तेऽन्ययत्नः यन्नामामङ्गलग्नं श्रुतमतकथितं यत्कृतो गोत्रधर्मः कृष्णस्यैतन्न चित्रं क्षितिपरहरणं कालचक्रायुधस्य जयति जननिवासो देवकी जन्मवादो यदुवरपर्षत्स्वैर्दोर्भिरस्यन्न धर्मं स्थिरचरवृजिनग्नः सुस्मितश्रीमुखेन व्रजपुरवनितानां वर्धयन् कामदेवम् इत्थं परस्य निजवर्त्मरिरक्षयात् लीलातनोस्तदनुरूप विडम्बनानि कर्माणि कर्मकषणानि यदुत्तमस्य श्रूयाधमुष्य पदयोरनुवृत्तिमिच्छन् मर्त्यस्तयानुसवं येदितया मुकुन्द श्रीमत्कथाश्रवण कीर्तनचिन्तयैति तद्धामद्दुस्तरकृतान्तजवापवर्गं ग्रामाद्वनं क्षितिभुजोऽपि ययुर्यधर्ताः ॐ इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे श्रीकृष्णचरितानुवर्णनं नाम 90तमोऽध्यायः इति दशमस्कन्धोत्तरार्धसमाप्तः। हरिः ओं तत्सत्। ओं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।